सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। षष्ठः श्लोकः। किरीटमकुटोल्लसत्कटकहारकेयूरयुं मणिस्फुरितमेखलं सुपरिवीतपीताम्बरं कलायकुसुमप्रभं गलतलोल्लसत्कौस्तुभं वपुस्तदयि भावये कमलजन्मने दर्शितम्। पदच्छेदः। किरीटमकुटोल्लसत् कटकहारकेयूरयुक् मणिस्फुरितमेखलं सुपरिवीतपीताम्बरं कलायकुसुमप्रभं गलतलोल्लसत्कौस्तुभं वपुः तत् अयि भावये कमलजन्मने दर्शितम्। अन्वयः। अयि भगवन्, किरीटमकुटोल्लसत् कटकहारकेयूरयुक् गलतलोल्लसत्कौस्तुभं मणिस्फुरितमेखलं सुपरिवीतपीताम्बरं कलायकुसुमप्रभं कमलजन्मने दर्शितं तत् वपुः भावये। विधिना अंतर्दृशा दृष्टम् अद्भुतं भगवतो रूपं वर्णयति। अयं श्लोकः ध्यानार्थम् अपि उचितोऽस्ति। अयि भगवन्, अयि अयं संबोधने, अयि भगवन् अहं तत् वपुः भावये। किं वपुः? कमलजन्मने दर्शितं वपुः। कीदृशं वपुः कमलजन्मने दर्शितं? किरीटमकुटोल्लसत् कटकहारकेयूरयुक् गलतलोल्लसत्कौस्तुभं मणिस्फुरितमेखलं सुपरिवीतपीताम्बरं कलायकुसुमप्रभं वपुः। किरीटमकुटोल्लसत् वपुः। किरीटं च मकुटं च ताभ्याम् उल्लसत् शोभमानं वपुः। किरीटं मकुटम् अनयोः आकृतिभेदोऽस्ति, स्थानानुसारमपि भेदोऽस्ति इति आचार्याः वदन्ति। शिरसि पुरः वर्तमानं किरीटं, पृष्ठतः वर्तमानं मकुटमिति। मूर्धनि पुरः वर्तमानेन अलङ्कारेण किरीटेन तथा तत्रैव पृष्ठतोवर्तिना मकुटेन अलङ्कारेण च अतिशयेन शोभमानं वपुः इत्यर्थः। कटकहारकेयूरयुक् वपुः। कटकाश्च हाराश्च केयूराश्च तैः युज्यते इति। कटकहारकेयूरयुक्। प्रकोष्ठस्थैः कटकैः अथवा वलयैः मुक्तादिभिः खचितैः हारैः तथा अंसदेशासक्ताभरणैः केयूरैश्च युक्तम्। कटकहारकेयूरालङ्कृतं वपुः। गलतलो उल्लसत् कौस्तुभं। गलतले उल्लसन् दीप्यमानः कौस्तुभः यस्य तत्। कण्ठदेशे विद्यमानेन कौस्तुभाख्येन मणिना अतिशयेन शोभमानं वपुः। मणिस्फुरितमेखलं। मणिभिः स्फुरिता मेखला काञ्ची यस्य तत्। परार्ध्य नानारत्ननिकरैः उज्ज्वला मेखला यस्मिन् तत्। नानाविधैः रत्नविशेषैः शोभित काञ्चीविशिष्टं वपुः। अग्रे सुपरिवीतपीताम्बरं। पीतम् अम्बरं पीताम्बरं। सुष्ठु परिवीतं पीताम्बरं यस्य तत्। अतिमोहन वेश विशिष्टतया परिहितं पीताम्बरं यस्मिन् तत् तथा। अतिमनोहरं यथा भवति तथा परिवेष्टित पीताम्बरं। कलायकुसुमप्रभं। कलायकुसुमप्रभा इव प्रभा यस्य तत् वपुः। प्रभया कलायकुसुमसदृशम् इत्यर्थः।
अनेन च भगवन्मूर्तेः सौकुमार्य अतिशयो व्यञ्ज्यते। एवं कमलजन्मने दर्शितं। कमले जन्म यस्य तस्मै ब्रह्मणे दर्शितं। कमलजन्मानम् अनुगृहीतुं दर्शितं भगवता प्रदर्शितं नयन गोचरीकृतं तत् तादृशं वपुः तव दिव्यमङ्गलविग्रहं भावये अहं ध्यायामि इति। सम्प्रति अहं पुनः पुनः स्मरामि। शिरसि किरीटमकुटाभ्यां पुरसि हारैः हस्तेषु कटककेयूरादिभिः गलतले कौस्तुभरत्नेन च शोभमानं नानारत्नैः शोभित काञ्चीविशिष्ट सुपरिवीतपीताम्बरं वसानं प्रभया कलाय कुसुमसदृशं ब्रह्मणे भगवता प्रदर्शितं यं दिव्यलीलाविग्रहं तमः ध्यायामि इति सारः। किरीटमकुटोल्लसत्कटकहारकेयूरयुं मणिस्फुरितमेखलं सुपरिवीतपीताम्बरं कलाय कुसुमप्रभं गलतलोल्लसत्कौस्तुभं वपुस्तदयि भावये कमलजन्मने दर्शितम्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।